श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अपरा त्वङ्कमन्यस्याः। अपरा त्वङ्कमन्यस्याः। तस्याश्चाप्यपरा भुजौ। तस्याश्चाप्यपरा भुजौ। अपरा त्वङ्कमन्यस्याः। अपरा त्वङ्कमन्यस्याः। तस्याश्चाप्यपरा भुजौ। तस्याश्चाप्यपरा भुजौ। ऊरू पार्श्वकटीपृष्ठम्। ऊरु पार्श्वकटीपृष्ठम्। अन्योन्यस्य समाश्रिताः। अन्योन्यस्य समाश्रिताः। ऊरू पार्श्वकटीपृष्ठम्। ऊरु पार्श्वकटीपृष्ठम्। अन्योन्यस्य समाश्रिताः। अन्योन्यस्य समाश्रिताः। अपरा त्वङ्कमन्यस्याः तस्याश्चाप्यपरा भुजौ ऊरुपार्श्वकटीपृष्ठम् अन्योन्यस्य समाश्रिताः। परस्परनिविष्टाङ्ग्यो। परस्परनिविष्टाङ्ग्यो। मदस्नेहवशानुगाः। मदस्नेहवशानुगाः। परस्परनिविष्टाङ्ग्यो। परस्परनिविष्टाङ्ग्यो। मदस्नेहवशानुगाः। मदस्नेहवशानुगाः। अन्योन्यस्याङ्गसम्पर्शात्। अन्योन्यस्याङ्गसंस्पर्शात्। प्रीयमाणा सुमध्यमाः। प्रीयमाणा सुमध्यमाः। अन्योन्यस्याङ्गसंस्पर्शात्। अन्योन्यस्याङ्गसंस्पर्शात्। प्रीयमाणा सुमध्यमाः। प्रीयमाणा सुमध्यमाः। अन्योन्यस्याङ्गसंस्पर्शात्। अन्योन्यस्याङ्गसंस्पर्शात्। प्रीयमाणा सुमध्यमाः। प्रीयमाणा सुमध्यमाः। परस्परनिविष्टाङ्ग्यो मदस्नेहवशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रीयमाणा सुमध्यमाः। एकीकृतभुजा सर्वाः। एकीकृतभुजा सर्वाः। सुषुपुस्तत्र योषितः। सुषुपुस्तत्र योषितः। एकीकृतभुजा सर्वाः। एकीकृतभुजा सर्वाः। सुषुपुस्तत्र योषितः। सुषुपुस्तत्र योषितः। अन्योन्यभुजसूत्रेण। अन्योन्यभुजसूत्रेण। स्त्रीमाला ग्रथिता हि सा। श्रीमाला ग्रथिता हि सा। अन्योन्यभुजसूत्रेण। अन्योन्यभुजसूत्रेण। स्त्रीमाला ग्रथिता हि सा। श्रीमाला ग्रथिता हि सा। एकीकृतभुजा सर्वाः सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण श्रीमाला ग्रथिता हि सा। मालेव ग्रथिता सूत्रे। मालेव ग्रथिता सूत्रे। शुशुभे मत्त षट्पदा। शुशुभे मत्त षट्पदा। मालेव ग्रथिता सूत्रे। मालेव ग्रथिता सूत्रे। शुशुभे मत्त षट्पदा। शुशुभे मत्त षट्पदा। लतानां माधवे मासि। लतानां माधवे मासि। फुल्लानां वायुसेवनात्। फुल्लानां वायुसेवनात्। लतानां माधवे मासि। लतानां माधवे मासि। फुल्लानां वायुसेवनात्। फुल्लानां वायुसेवनात्। मालेव गलिता सूत्रे शुशुभे मत्त षट्पदा। लतानां माधवे मासि फुल्लानां वायुसेवनात्। अन्योन्यमाला ग्रथितम्। अन्योन्यमाला गतितम्। संसक्तकुसुमोचयम्। संसक्तकुसुमोचयम्। अन्योन्यमाला ग्रथितम्। अन्योन्यमाला गतितम्। संसक्तकुसुमोचयम्। संसक्तकुसुमोचयम्। व्यतिवेष्टितसुस्कन्धम्। व्यतिवेष्टितसुस्कन्दम्। अन्योन्यभ्रमराकुलम्। अन्योन्यभ्रमराकुलम्। व्यतिवेष्टितसुस्कन्धम्। व्यतिवेष्टितसुस्कन्दम्। अन्योन्यभ्रमराकुलम्। अन्योन्यभ्रमराकुलम्। अन्योन्यमाला गतितम्। संसक्तकुसुमोचयम्। व्यधिवेष्टितसुस्कन्दम् अन्योन्यभ्रमराकुलम् आसीद्वनविमोद्धूतम् आसीद्वनमिवोद्धूतम् स्त्रीवनं रावणस्य तत् श्रीवनम् रावणस्य तत् आसीद्वनमिवोद्धूतम् आसीद्वनमिवोद्धूतम् स्त्रीवनं रावणस्य तत् श्रीवनम् रावणस्य तत् उचितेष्वपि सुव्यक्तम् उचितेष्वपि सुव्यक्तम् न तासां योषितां तदा न तासाम् योषिताम् तदा उचितेष्वपि सुव्यक्तम् उचितेष्वपि सुव्यक्तम् न तासां योषितां तदा न तासाम् योषिताम् तदा आसीद्वनमिवोद्धूतम् श्रीवनम् रावणस्य तत् उचितेष्वपि सुव्यक्तम् न तासाम् योषिताम् तदा विवेकः शक्य आधातुम् विवेकशक्य आदातुम् भूषणाङ्गाबरस्रजाम् भूषणाङ्गाभरस्रजाम् विवेकः शक्य आधातुम् विवेकशक्य आदातुम् भूषणाङ्गाम्बरस्रजाम् भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे रावणे सुखसंविष्टे ता स्त्रियो विविधप्रभाः ता स्त्रियो विविधप्रभाः रावणे सुखसंविष्टे रावणे सुखसंविष्टे ता स्त्रियो विविधप्रभाः ता स्त्रियो विविधप्रभाः विवेकशक्य आदातुम् भूषणाङ्गाम्बरस्रजाम् रावणे सुखसंविष्टे ता स्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः ज्वलन्त काञ्चनादीपाः प्रैक्षन्ता निमिषा इव प्रैक्षन्ता निमिषा इव ज्वलन्तः काञ्चनादीपाः ज्वलन्त काञ्चनादीपाः प्रैक्षन्ता निमिषा इव प्रैक्षन्ता निमिषा इव राजर्षि पितृदैत्यानां राजर्षि पितृदैत्यानाम् गन्धर्वाणां च योषितः गन्धर्वाणाम् च योषितः राजर्षिर्पितृदैत्यानां राजर्षि पितृदैत्यानाम् गन्धर्वाणां च योषितः गन्धर्वाणाम् च योषितः ज्वलन्त काञ्चनादीपाः प्रैक्षन्ता निमिषा इव राजर्षि पितृदैत्यानाम् गन्धर्वाणाम् च योषितः राक्षसानां च या कन्याः राक्षसानाम् च या कन्याः तस्य कामवशं गताः तस्य कामवशम् गताः राक्षसानां च या कन्याः राक्षसानाम् च या कन्याः तस्य कामवशं गताः तस्य कामवशम् गताः युद्धकामेन ता सर्वा युद्धकामेन ता सर्वा रावणेन हृता स्त्रियः रावणेन हृता श्रियः युद्धकामेन ता सर्वा युद्धकामेन ता सर्वा रावणेन हृता स्त्रियः रावणेन हृता श्रियः राक्षसानाम् च या कन्याः तस्य कामवशम् गताः युद्धकामेन ता सर्वा रावणेन हृता श्रियः समदा मदनेनैव समदा मदनेनैव मोहिता काश्चिदागताः मोहिता काशिता गताः समदा मदनेनैव समदा मदनेनैव मोहिता काश्चिदागताः मोहिता काशिता गताः युद्धमदनेनैव मोहिता काशिता गताः न तत्र काश्चित् प्रमदा प्रसह्य न तत्र काचित् प्रमदा प्रसह्य न तत्र काश्चित् प्रमदा प्रसह्य न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः वीर्योपपन्नेन गुणेन लब्धाः वीर्योपपन्नेन गुणेन लब्धाः वीर्योपपन्नेन गुणेन लब्धाः। न चान्यकामापि न चान्यपूर्वा। न चान्यकामापि न चान्यपूर्वा। न चान्यकामापि न चान्यपूर्वा। न चान्यकामापि न चान्यपूर्वा। विना वरार्हां जनकात्मजां ताम्। विना वरार्हां जनकात्मजां ताम्। विना वरार्हां जनकात्मजां ताम्। विना वरार्हां जनकात्मजां ताम्। न तत्र काचित् प्रमदा प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः। न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजां ताम्। न चाकुलीना न च हीनरूपा। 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 न दक्षिणा नानुपचारयुक्ता। न दक्षिणा नानुपचारयुक्ता। न दक्षिणा नानुपचारयुक्ता। न दक्षिणा नानुपचारयुक्ता। भार्या भवत्तस्य न हीनसत्त्वा। भार्या भवत्तस्य न हीनसत्त्वा। भार्या भवत्तस्य न हीनसत्त्वा। भार्या भवत्तस्य न हीनसत्त्वा। न चापि कान्तस्य न कामनीया। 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 न चाकुलीना न च हीनरूपा। न दक्षिणा नानुपचारयुक्ता। भार्या भवत्तस्य न हीनसत्त्वा। न चापि कान्तस्य न कामनीया। बभूव बुद्धिस्तु हरीश्वरस्य। बभूव बुद्धिस्तु हरीश्वरस्य। बभूव बुद्धिस्तु हरीश्वरस्य। बभूव बुद्धिस्तु हरीश्वरस्य। यदीदृशी राघव धर्मपत्नी। यदीदृशी राघव धर्मपत्नी। यदीदृशी राघव धर्मपत्नी। यदीदृशी राघव धर्मपत्नी। इमा यथा राक्षसराजभार्याः। इमा यथा राक्षसराजभार्याः। इमा यथा राक्षसराजभार्याः। इमा यथा राक्षसराजभार्याः। सुजातमस्येति हि साधुबुद्धेः। सुजातमस्येति हि साधुबुद्धेः। सुजातमस्येति हि साधुबुद्धेः। सुजातमस्येति हि साधुबुद्धेः। बभूव बुद्धिस्तु हरीश्वरस्य। यदीदृशी राघव धर्मपत्नी। इमा यथा राक्षसराजभार्याः। सुजातमस्येति हि साधुबुद्धेः। पुनश्च सोचिन्तयदार्तरूपो। पुनश्च सोचिन्तयदार्तरूपो। पुनश्च सोचिन्तयदार्तरूपो। पुनश्च सोचिन्तयदार्तरूपो। ध्रुवं विशिष्टा गुणतो हि सीता। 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 अथायमस्यां कृतवान् महात्मा। अथायमस्यां कृतवान् महात्मा। अथायमस्यां कृतवान् महात्मा। अथायमस्यां कृतवान् महात्मा। लङ्केश्वर कष्टमनार्यकर्म। लङ्केश्वर कष्टमनार्यकर्म। लङ्केश्वर कष्टमनार्यकर्म। लङ्केश्वर कष्टमनार्यकर्म। पुनश्च सोचिन्तयदार्तरूपो। ध्रुवं विशिष्टा गुणतो हि सीता। अथायमस्यां कृतवान् महात्मा। लङ्केश्वर कष्टमनार्यकर्म। इत्यार्षे। इत्यार्षे। श्रीमद् रामायणे। श्रीमद् रामायणे। वाल्मीकीये। वाल्मीकीये। आदिकाव्ये। आदिकाव्ये। चतुर्विंशति सहस्रिकायां। चतुर्विंशति सहस्रिकायां। संहितायां। संहितायां। सुन्दरकाण्डे। सुन्दरकाण्डे। सङ्कुलान्तःपुरं नाम। सङ्कुलान्तःपुरं नाम। नवमः सर्गः। नवमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।